या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमाम् आज्ञाय जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयतां चान्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। श्री गुरुभ्यो नमः। सर्वेषां स्वागतं करोमि। सम्प्रति नमस्ते महोदय। निजन्तानां स्वागतं। ये जनाः वीडियो उद्घाटयितुं शक्नुवन्ति कृपया उद्घाटयेयुः। मम कृते सुलभं भवति। सम्प्रति निजन्तानाम् अध्ययनम् अस्माभिः क्रियमाणमस्ति। गतवर्गत्रये वयं निजन्तः किं, निजन्त कथं प्रयोगः, निजन्तानां प्रयोगः कथं भवति एतस्मिन् विषये किञ्चित् दृष्टवन्तः। भवन्तः सर्वे अवगन्तुं शक्नुवन्ति खलु यत् मया पाठितम् आसीत् गतवर्गे? आं तस्मिन् कापि महोदय। शङ्का अस्ति? अस्तु तर्हि निजन्तानां रूपं वयं दृष्टवन्तः, रूपाणि वयं दृष्टवन्तः। वाक्ये कथं तेषां प्रयोगः करणीयः एतदपि अस्माभिः दृष्टः। तर्हि ऋजन्ते सर्वत्र सर्वत्र सर्वदा ऋजन्ते क्रियाद्वयं भवति। यथा अहं वदामि यत् बालकः तण्डुलं पचति, पिता बालकेन तण्डुलं पाचयति। अत्र पचनं क्रिया बालकः करोति, पिता प्रेरणायाः क्रिया करोति, प्रेरणा ददाति, सापि एका क्रिया। पचनपि क्रिया सा बालकः करोति। इदानीं यः णिजन्तवाक्ये यः प्रेरणां ददाति सः णिजन्तकर्ता प्रथमा विभक्तौ भवति। णिजन्तकर्ता प्रथमा विभक्तौ भवति। णिजन्तक्रियापदं सर्वदा कर्तारम् अनुसरति, प्रयोजककर्ता अथवा प्रेरककर्तारम् अनुसरति। अत्र पिता पाचयति इति अस्ति, बालकः पचति, पिता बालकेन पाचयति इति वयं कर्तुं शक्नुमः। तस्मात् बहवः सामान्यरूपेण प्रेरितकर्तुः अथवा प्रयोज्यकर्तुः तृतीया विभक्तिः भवति इति अपि अस्माभिः ज्ञातम्। परन्तु प्रेरककर्तुः सर्वदा प्रथमा विभक्तिः एव भवति खलु। कुत्र कुत्र द्वितीया भवति, कुत्र तृतीया भवति वा एतस्मिन् विषये किञ्चित् अस्माभिः द्रष्टुम्। तस्मात् पुनः एकवारं विवरणं वयं पश्यामः। अत्र पश्यन्तु, शिशुः वस्त्रं धरति। अत्र माता इति प्रेरककर्ता अस्ति, शिशुः प्रेरितकर्ता अस्ति। अत्र णिजन्तकर्ता यः अस्ति सः सर्वदा प्रथमा विभक्तौ भवति, तथा णिजन्तक्रियापदं कर्तारम् अनुसरति। तथा माता अस्ति प्रथमा विभक्तौ, धारयति इति अपि
कर्तारम् अनुसरति। यदा कर्ता एकवचने अस्ति चेत् एकवचने क्रियापदम् अपि भवेत्, द्विवचने स्तः तर्हि द्विवचने अपि क्रियापदं भवति। अन्यत्र ये अन्य कर्मपदं वाक्ये अन्य पदानि सन्ति, षष्ठी भवेत् वा सप्तमी भवेत् वा, एतस्मिन् कोऽपि परिवर्तनं न भवति। णिजन्तकर्ता प्रथमा, तर्हि माता धारयति। इदानीं कर्म अस्ति अत्र वस्त्रम्, एवमेव वयं स्थापयामः, मास्ता वस्त्रं धारयति। इदानीं द्वितीया भवति वा तृतीया भवति, सामान्यरूपेण तृतीया भवति। माता शिशुना वस्त्रं धारयति। अवगन्तुं शक्नुवन्ति वा? माता शिशुना वस्त्रं धारयति। हिंदी भाषायां यदा अहं वदामि चेत् माता शिशु को वस्त्र पहनाती है, शिशु पहनता है, माता पहनाती है। ठीक है। इदानीं सोमशेखर महोदय कृपया द्वितीयं वाक्यं कृपया वदतु। कृपया निजन्तेन परिवर्तनं करोतु कृपया। सः धनं ददाति, अहम् इति प्रेरककर्ता। आं महोदय। सः धनं ददाति, अहं दापयामि, अहं धनं दापयामि, अहं तेन धनं दापयामि। उत्तमम्। अहं तेन धनं दापयामि। आं महोदय। धन्यवादः। सविता महोदय कृपया तृतीयं वाक्यं वदति वा? अन्म्यूट् भवतु। गणेशः महाभारतम् अलिखत्। स्टेप बाय स्टेप। यस, व्यासः अलेखयत्। व्यासः महाभारतम् अलेखयत्। व्यासः गणेशेन महाभारतम् अलेखयत्। पुनः वदतु एकवारं। व्यासः गणेशेन महाभारतम् अलेखयत्। गणेशेन नकार हलन्त नास्ति खलु? हलन्त नास्ति। अस्यां भाषायां गणेशेन महाभारतम् अलेखयत्। व्यासः गणेशेन महाभारतम् अलेखयत्। पुनः एव मया उक्तमासीत् अलेखयत् इति मध्ये स्टॉप नास्ति खलु? अलेखयत् इति न, अलेखयत्। अस्तु, धन्यवादः भगिनी। लक्ष्मी रामचंद्रन महोदय चतुर्थं वाक्यं। वयं वस्त्राणि क्षालयिष्यामः। वयं वस्त्राणि क्षालयिष्यामः। सः वस्त्राणि क्षालयिष्यति। उत्तमम्। सः तेन वस्त्राणि। वयं बहुवचन अस्ति भगिनी। सः अस्मद्रूपम् अस्ति। अस्माकं सः अस्माकं वस्त्राणि। अस्माकं का विभक्ति भवति? अस्माकं तृतीया विभक्ति। षष्ठी। ओ सॉरी षष्ठी। तेन तैः। ओके। सो सः मया सः अस्माकं मया अस्माभिः वस्त्राणि। मया आवाभ्यम् अस्माभिः। मया आवाभ्याम् अस्माभिः। सो अस्माकं पुनः अस्माकं केन कारणेन? नो, आई एम गेटिंग कंफ्यूज्ड।
So Sah, let us go. That's why I told you. Let us Yeah. go step by step. Yeah. Saha kshalayishyati. चालयिष्यति सः इदानीं कर्मपदम्. सः वस्त्राणि क्षालयिष्यति उत्तमम्. इदानीं वयम् इति पदस्य तृतीया विभक्तौ भवति. इदानीं वयं प्रथमा अस्ति, तस्य तृतीया विभक्तौ बहुवचने. तृतीया विभक्ति अस्माभिः. तर्हि सः अस्माभिः वस्त्राणि क्षालयिष्यामः क्षालयिष्यति. उत्तमं. सः अस्माभिः वस्त्राणि क्षालयिष्यति. अवगम्यते खलु? आं महोदय. क्वचित् प्रेरित कर्तुः द्वितीया विभक्तिः अपि भवति. दशरथः रामं वनं गमयति. विदूषकः सर्वान् हासयति. गुरुः शिष्यान् व्याकरणं बोधयति. माता मां शालां प्रापयति. अत्र अस्माकं मनसि प्रश्नः स्यात्, कुत्र द्वितीया कुत्र तृतीया वा करणीयम्? एकं सूत्रं पाणिनिना दीयते. गति बुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मकाणाम् अणिकर्ता सरणौ कर्म भवति. पंचधा, there are 5 divisions of dhatus. गत्यर्थक धातवः, बुद्ध्यर्थक धातवः, प्रत्यवसानार्थक धातवः, शब्दकर्मणा धातवः, अकर्मकाणां धातवः. Gati, the dhatus which shows some mobility or movement. Buddhi, to know, to understand. Pratyavasanartha, to eat, to partake, to ingest, to drink. Shabda karma, yasya karma eva shabdha bhavati. Vedam adhyapayati, vedam iti shrutihi. So, Geetam gapayati, it's like that. Geetam is sound. Patham pathayati is sound. So, eteshu yada anikarta is a non-anijantakarta, who is actually the doer. If the vakya is not anijanta vakya, he is actually the doer. Sa geetam gayati, aham taya geetam gapayami. So here it is sabda karma, it will be dvitiya. Samanya rupe tritiya bhavati. So what will be the case? It will be tam geetam gapayami. So, Mahodaya, atra third sentence not clear, Mahodaya. Previous one. Mata mam shalam prapayati. Atra kimartam mam iti dvitiya vibhakti मध्ये अस्ति. गत्यर्थक धातवः. गत्यर्थक प्राप्नोति, आपयति, व्यापति से सर्वे गत्यर्थक धातवः सन्ति. Gatyarthaka means to show something. Not moving. It's not always moving. Here it shows Mata makes me reach the school. He drops me to school. Basically, she carries me with her and she drops me to school. It involves a movement from home to the school. Astu Mahodaya. So these 5 things we have to keep in mind always while forming the sentences. Gati, buddhi, pratyavasanartha, shabda karma, akarmaka. So that in the 5 cases, anikarta. What is anikarta? In the nijanta vakya, which is a non-nijanta karta, prerita karta athva prayojya karta, which was the original doer, right? Saha anau ityukte nijante karma padam prapnoti, karma sanya prapnoti. Atra pashyantu gatyarthakaha gatim suchayati. Dasharatha ramam vanam gamayati. Mata mam shalam prapayati. Gacchati, agacchati, yati, prapnoti, apnoti.
ते सर्वे धातवः गत्यर्थका धातवः सन्ति। अनेन प्रेरितकर्तुः द्वितीया विभक्तिः भवति। पुनः ज्ञानार्थकः टू नो टू अंडरस्टैंड। गुरुः शिष्यान् व्याकरणं बोधयति। जाम्बवान् हनुमन्तं स्वपराक्रमं ज्ञापयति। बुध्यते, जानाति, अवगच्छति, वेत्ति एते सर्वे धातवः ज्ञानार्थक धातवः। भोजनार्थकः प्रत्यवसानार्थ। यजमानः विप्रान् भोजयति। माता शिशुं क्षीरं पाययति। भुङ्क्ते, पिबति, अश्नाति एते धातवः। We have some vikalpa, some exceptional dhatus also. We will come later on. Even though they belong to these groups, but they still have some different vibhakti. So first gati, buddhi, pratyavasanartha, shabda karma, akarmakanam, anikarta sa णौ कर्म भवति। शब्द कर्माणः येषां धातूनाम् अर्थः एव किंचित कर्म शब्दः भवति। यथा गुरुः शिष्यान् वेदम् अध्यापयति। वेदम् इति श्रुतिः, केवलं श्रुतिः। सः बालान् श्लोकान् उच्चारयति। You make some sound. वेदम् अधीते, श्लोकम् उच्चरति, गीतं गायति, पाठं पाठयति। एते धातवः द्वितीया विभक्तौ एतेषु वाक्येषु अणिकर्तुः द्वितीया विभक्तौ भवति। इदानीम् अन्तिमम् अकर्मकाणाम्, intransitive verbs। विदूषकः सर्वान् हासयति। माता शिशुं स्नापयति अथवा स्नपयति। सारथिः अश्वान् धावयति। हसति, अस्ति, स्नाति, धावति, तिष्ठति, उपविशति। एतादयः धातवः अकर्मकाः धातवः सन्ति। एतेषां प्रयोगेन अणिकर्तुः द्वितीया विभक्तिः भवति। एतावत् पर्यन्तम् अवगन्तुं शक्नुवन्ति खलु? शङ्का नास्ति? शङ्का अस्ति चेत् पृच्छन्तु खलु। इदानीम् अपवादः। What Panini has done, he made a general rule. Said all out of, say, for example, 2000 dhatus, 80 to 90% of the dhatus will have a tritiya vibhakti. Then maybe, so for example, let us say 80% have tritiya vibhakti. Then after that, this 5 classes, gati, buddhi, shabda, ete dhatava santi. In that case, that anikartuhu dvitiya vibhakti bhavati. Now, out of these town, there are some special dhatus which have tritiya vibhakti. So, nayati, vahati, anayati. These are all gatyarthaka dhatavaha, but still they get tritiya vibhakti. These are which we have to remember. First, we have to remember these dhatus, and then we go to the second step of gati, buddhi, pratyavasanartha. And then, if we eliminate that particular dhatus are not belonging to particular category, then anikartuhu tritiya vibhakti bhavati. So, nayati, anayati, swami sevakena khatam anayayati. He makes, the swami or the master makes his servant bring the pot. He is not bringing, but he makes his servant bring the pot. महोदय, अत्र अति खादति इति भोजनार्थक. Let me come. I have just taken the second sentence. Don't go before.
First, you Astu, hear me Mahoday. out. Hear me out. I have already explained this in the last class. I'm just doing a revision, right? Because this is very important thing. I'm just going it again. So, vahati. Vahati saha maya bharam vahayati. Aham bharam vahami saha vahayati. So, nayati, anayati, vahati. Instead of this being katyarthaka dhatavah, we will have to use tritiya vibhakti. Now, these are special dhatus like atti, khadati, and bhakshayati. Even though they are pratyavasanartha, they will have tritiya vibhakti. These are exceptions to the rule of gati, buddhi, pratyavasanartha. So, atti, khadati, and bhakshayati. Saha balakaihi annam adayati. Adayati, atti, adayati, अथवा खादयति. भक्षयति तृतीया सह बालकैः मोदकं भक्षयति. शब्दायति इति नाम धातु क्यंग प्रत्यय परे नाम धातु भवति. एते अपि एतस्य उपयोगेन अपि तृतीया विभक्तिः भवति. माता देवदत्तेन शब्दाययति. शब्दाययति. He just calling out Devadatta. She. Mata is calling out Devadatta. So this is a unimportant, if I say, just not that important to remember. Pashyati, which is very important. Pashyati itasya prayogena dvitiya bhavati. Pashyati dvitiya bhavati. This is a special rule governing all this. I'll explain a little bit later. Jalpati, bhashate, vilapati. All these are sound like akarmakanam athva tu shabda karmakanam. So they just stressed for this. You have to use dvitiya vibhakti only. Pita putram dharmam jalpayati. Even though dharmam jalpayati, dharma is not a shabda karma. Right? Dharma is not a shabda karma. But still it is in dvitiya vibhakti. That is why it is an exception. Pita putram dharmam bhashayati. Similarly, bhash dhatu ityasya karma padam kim dharmam. But dharma is not a shabda karma. So it will, but still it will fall into this apvadaha. Jalpati, bhashate, vilapati. Dvitiya vibhaktau bhavati. Anikartuhu. Now, any questions? महोदय तत्र त्वं मां तव चित्रं दर्शय अस्ति खलु तत्र दर्शयसि दर्शय लोट लकारे भवति खलु लोट लकारे ओके न लकारे अस्ति मध्यमपुरुष अस्ति अत्र मध्यमपुरुष त्वम् अस्ति चेत् दर्शयसि लट् लकारे दर्शयसि लोट लकारे दर्शय न दर्शयसि अपि वक्तुं शक्नोमि लट् लकारे दर्शयसि ओके हियर इट इज लोट लकार दर्शय ओके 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 महोदय कृपया इंग्लिश में मीनिंग ऑफ दैट सेंटेंस त्वं मां तव चित्रं दर्शय you make me see your pictures you त्वं मां तव चित्रं दर्शय you show me your picture you show me your picture तव चित्रं दर्शय okay okay I am seeing your picture but you are making or you make me see your picture it's like that you make me you show me your picture or you make me see your picture okay धन्यवादः महोदय स्वागतम् इदानीं यथा मया पूर्वम् उक्तं भक्षति अत्र किञ्चित् विशिष्टमस्ति अत्र यदा हिंसा क्रिया भवति हिंसा क्रिया अथवा अहिंसक अपि क्रिया भवति when we are eating something there can be two kriyas it can be hinsa
लाइक धेनुः सस्यानि खादन्ति, गोपालकः धेनुः सस्यानि खादयति. Here the dhenu is doing it is she is uprooting the grass, making means making some sort of a hinsa and eating it directly. Okay, here it is called dvitiya vibhakti, bhakshayati. But when I am not making any kind of a hinsa, so it will be in tritiya, like ayojakah vipraihi bhojanam bhakshayati. So I am just making brahmanas to make them eat. I am offering the food to them for eating. I am not doing any hinsa. Pratyaksha hinsa nasti yatra. So in that case, it will be tritiya. Do I need to repeat it? So महोदय ये in this, actually in this level, so it is just see that you don't have, if you don't want to go to the deeper thing, you can leave it or let it go. But if you want to understand the topic, that is why I'm trying to go a little bit deeper than what is the COVID, actually COVID, what is that? It's called Pathyakramaha. So here, So 1 minute. So if even with the baby, with the child, if you forcibly make the child to no, eat, here it is not an hinsa. okay. Hinsa is not a, you are making him, so even if he's crying and you are making him, feeding him, it is not Huh. an hinsa. Oh, okay. You are basically what happens, even if we cook the food, we are actually that particular vegetable is also been uprooted from the soil and it is cut, and this also is an hinsa sort of. But Okay. it is not a, but what here we are doing is now it is apratyaksha hinsa. So Okay. we are not doing the hinsa in front of us. And at the time was uprooting the vegetable, it was hinsa. Okay. So when the Gopalaka Mm. made the cows eat the grass, so cow was literally pulling out the grass from the soil and eating directly. So it Mm. was pratyaksha hinsa. Okay. Here at the time of our Cows cooking, don't we actually don't. pull grass directly from the soil with their mouths, like you might pull a plant. Instead, they have a unique way of 1 eating. minute. Now, Some when AAS. a cow uses Just take it. Okay. Sorry. AAS started on its own. Okay. महोदय अस्तु प्रश्नः महोदय हिंदी में बता सकते हैं ये हाँ, क्या परंतु वटुः अन्नं भक्षति पिता वटुना अन्नं भक्षयति. जैसे मैंने कहा कि देखिए इसमें भक्षयति में दो तरह के होते हैं उसका अर्थ. एक तो हिंसात्मक इसका होता है और दूसरे हिंसा नहीं होती. हमको हिंसा दिखती नहीं है ऐसा हम बोल सकते हैं. जैसे जब गाय घास खाती है या चरवाहा गाय को घास खिलवाता है तो उसमें गाय क्या करती है, डायरेक्ट भूमि से गाय को खींच करके खा लेती है. ठीक है, उसमें कोई रेडीमेड उसको परोसता नहीं है. यहाँ पर आपको हिंसा दिखती है, तो यहाँ जहाँ हिंसा दिखे तो उसमें आपको द्वितीया लगती है. और यहाँ पर वटुः अन्नम भक्षति, वटुः का मतलब हुआ कि कोई भी ब्राह्मण का हो, ब्राह्मण को यहाँ पर आप ब्राह्मण ही बोल सकते हैं, वो भोजन कर रहा है और पिता वटुना अन्नम भक्षयति, उसका पिता है वो उसको या जो भी मेरा पिता है वो उसको खाना खिला रहा है. इसमें कोई तरह की हिंसा नहीं हुई, इसीलिए इसमें तृतीया है. ये जो एक्सेप्शंस मैंने यहाँ पर दिया था ना, भक्षयति में तृतीया लगेगी, तो ये उसका यहाँ पर एक्सेप्शंस का मैंने डिटेल यहाँ पर लिखा है. कहाँ पर द्वितीया होगी आप जब आगे पढ़ेंगे. हम लोग का क्या है कि भाई सिर्फ कोविड करके छोड़ने का मेरा ये प्रश्न नहीं है कि मैं इसीलिए आपको नहीं सिखा रहा हूं, लेकिन मैं आपको एक सब्जेक्ट सिखा रहा हूं. ठीक है, कोविड का परीक्षा तो है, आप पास हो जाएंगे, बट एक आपको जब सब्जेक्ट पढ़ना है तो आपका इसके आजू बाजू में जहां पर हो कम से कम 90-95% आपको समझ में आना चाहिए कि कहाँ पर जब आप आगे को शास्त्र पढ़ेंगे
तो कोई नाटक पढ़ेंगे तब उसमें ऐसे यूसेज आएंगे। तो तब निकुंज महोदय ने तो ऐसा पढ़ाया था, मतलब ये मत सोचिए कि ऐसा भी होता है, ऐसा प्रयोग भी दिखता है। जी ठीक है ना, मैं इसीलिए आपको सब माइन्यूट जिसको बारीकी से आपको समझा रहा हूँ ये सब चीज। कोविद की पुस्तक में ये नहीं मिलेगा आपको। जी। यहाँ धेनव है सस्यम भक्षन्ति, गाय घास खा रही है। हाँ, गोपाल है, धेनुः धेनुः सस्यम सस्यम भक्षयति। भक्षयति। गोपाल गाय को घास खिला रहा है। हाँ, यहाँ और पर यहाँ धेनु की द्वितीया है। देखिए, हम्म, धेनु की द्वितीया विभक्ति बहुवचन में है, धेनु। जी ठीक है। धन्यवाद मैम। और यहाँ पर आप देखिए, वटुः अन्नम भक्षति, पिता वटुना अन्नम भक्षयति। यहाँ हम्म, पर कोई हिंसा क्रिया नहीं है, इसीलिए तृतीया है। जी समझ में धन्यवाद। आ रहा है सबको? हाँ So महोदय। when we are making a sentence of Anijanta, first we have to keep this mind this exceptional dhatus. Nayati, vahati, anayati, atti, khadati, bhakshati, and pashyati. So if the particular dhatu is either of them or not. If it is not that, then we go to the second step of gati, buddhi, pratyavasanartha, shabda, karma, akarma kahanam. Whether this dhatu falls in these categories or not. If falls in this category, then accordingly we have to use a dvitiya vibhakti. And apart from all these dhatu, whatever been mentioned, all other dhatus, in the usage of which the anikarta will always get a tritiya vibhakti. Anikarta is prerita karta or prayojya karta. Sir, so we can use like this, no? Pida tena dandena praharayati. Tena Dandena praharayati. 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 Kena karanena. So he directly beating him or he makes someone to beat him Make someone. some, yeah. Kam praharayati. So Um, किसको मरवा रहा है वो, किसको तो एक तो आप देखिए, पिता जैसे okay. बालक को मारता है और पिता बालक से किसी और को मरवाता है। तो इसमें आपको हिंसा तो नहीं हुई, इसमें आपको प्रहार करना है। उसमें भी हृ धातु का स्पेशल है, तो है आहार विहार, उसमें अलग अलग जहां पर मीनिंग होता है। हृ धातु बहुत स्पेशल है, हृ और क्रो धातु, उसका मीनिंग हमेशा चेंज होता है। जैसे आप जैसे जैसे उपसर्ग लगाएंगे उसके हिसाब से उसका चेंज हो जाएगा। जैसे आहार विहार प्रहार, ऐसे जैसे जैसे उसका अर्थ चेंज होते जाएगा उसके हिसाब से उसका कर्मत्व भी मिलेगा। whether the क्रियापद will have a karma or not. If it is a karma pada, then we'll have to think about this. If you want, if I have time, we will go a little bit into that Re and Kri dhatu. But this will confuse you, so focus on this at this moment. Okay. Now, Gatyarthaka dhatavah parantu tritiya. So this is a Vartik, which we have said that these are exceptional dhatus. Ni, vahyor, na. This is a Vartika of the sutra Gati, Buddhi, Pratyavasana. These are exception. Apavadaha santi. Nayati, vahati. I had explained it last time also. In the vahe, vahati, there is only one where it is tritiya, it is dvitiya. So in case of a sarathi or sutaha, so ashwaha ratam vahanti. It's a non-nijant vakya. Sarathi athva sutaha ashwan ratham vahayati. Ashwan ratham vahayati. Here we have just said that in the case of vahati, it will be tritiya. But here also there is a little bit of exception in case of a sarathi. If it is sarathi is making the
horses carry the aratha, in that case only the ashwa will get a dvitiya vibhakti, not tritiya. Swena. This is as what would be the exception to the exception. So first we'll see gati buddhi pratyavasanato. So this va dhatu, it should fall in the gatyarthaka dhatu. Then he said this particular dhatu, bhati, should be an exception. So Right. out of this dhatu, so we'll get a tritiya. Sevakena athva maya bharam vahayati. But again, there is a vartika of still the exception of this vartika, saying that if the sarathi is there making the horse carry the ratham, in that case only it will be a dvitiya and not tritiya. Avagamyate? This is a very, very special case. So in that case, it will be dvitiya only. So vartik, this vartik will not fall. So in that case, that gati buddhi will still prevail. Now, भोजनार्थकः प्रत्यवसानार्थ किंतु तृतीया अति खादति भक्षयति वार्तिका अस्ति अति खाद्योर्न. This is a vartika sutra. Now there is a special of drish dhatu. Drish dhatu in darshayati or in parasmaipadi rupam, it will be always dvitiya. Mind that. I have said that previously darshayati is some placial I would like to talk about. So dvitiya, this darshayati falls in some, this is called a gnanarthaka dhatu, having a special meaning. So darshayati, if we are using in a parasmaipadi rupam, because rijanta both have a parasmaipadi as well as asmanipadi rupam. In case of a darshayati, it will be nityam dvitiya. Nityam dvitiya. But in case of a darshayate, it will be a vikalpa. It can be a dvitiya as well as tritiya. This will not get anywhere. Darshayati, in case of a parasmaipadi, it will be a dvitiya. But darshayate, in case of a atmanepadi, it will be an optional vivaksha. You can put it or you cannot put it in tritiya. You can put it tritiya or dvitiya. So pita balakam athva balakena shukam darshayate. Only case of a drish dhatu. In case of a parasmaipadi nijanta, it will be only dvitiya. But in case of a atmanepadi nijanta, it can be either dvitiya or tritiya. It's up to you, whichever you choose. Anya dhatavah tritiya bhavati. So last time Maithili Bhagini or someone else asked me regarding the smru dhatu and ghra dhatu. There is a special of smru dhatu and ghra dhatu. Although these are falling under buddhyarthaka dhatu, but they have some special gnana or special artha. So in case of this particular thing, it will not have a tritiya, dvitiya vibhakti, but tritiya vibhakti. Pita balakena pushpam khrapayati and mata balikaya gurum smarayati. So here the pita is making this boy smell the flower. Balakha pushpam jikrati, pita balakena pushpam khrapayati. So just by going through this sutra called Gati Buddhi Pratyavasanartha, so you think that this will be a Buddhyarthaka dhatu having a special meaning. So it will be a Dvitiya, but there is a Nisheda or a Vartika that Smro
and ghra, in that case of dhatus, will be a tritiya. Pita balakena pushpam ghrapayati, mata balikaya gurum smarayati. Please don't annotate anything. अस्तु, एतावत् पर्यन्तम् अवगम्यते वा? आं महोदय। आं महोदय। Don't write anything on the screen, please. This was the starting of today's class. ऋजन्ते कर्तृद्वयं भवति यतोहि क्रियाद्वयं भवति। प्रेरककर्ता यः प्रेरणां ददाति, यः अन्येन क्रियां कारयति, सः क्रियां न किमपि न करोति। प्रेरितकर्ता अथवा प्रयोज्यकर्ता मूलक्रियायाः कर्ता। ऋजन्तस्य कर्तरि प्रयोगे प्रेरककर्तुः प्रथमा विभक्तिः भवति। क्रियापदं प्रेरककर्तारम् अनुसरति। अन्येषु पदेषु परिवर्तनं न भवति। प्रेरितकर्तुः द्वितीया अथवा तृतीया विभक्तिः भवति। कुत्र कुत्र नी वह अद खाद तृतीया। दृश in case of a परस्मैपदी द्वितीया। गति बुद्धि प्रत्यवसानार्थ शब्दकर्म अकर्मकाणां प्रयोगे द्वितीया। अन्येषां प्रयोगे द्वितीया। अवगन्तुं शक्यते वा? शङ्का अस्ति चेत् पृच्छन्तु। न महोदय। अवगतम्। तो बालकः तण्डुलं पचति। अत्र मूलक्रियायाः कर्ता अस्ति बालकः। यदा ऋजन्तवाक्यं परिवर्तनं कुर्मः चेत् पिता बालकेन तण्डुलं पाचयति। So Pita makes the boy cook the rice. So please note that the cooking is done by the balaka only. Pita is just making him cook the rice. So क्रियापदं सर्वदा कर्तारम् अनुसरति। यत्किमपि वचनं भवेत् अथवा तस्मिन्नेव पुरुषं भवेत्। त्वं मया तण्डुलं पाचयसि, त्वं पाचयसि, अहं पाचयामि, अहं पाचयामि. You just have to focus this thing, then whatever is at the Kriya Pada or whatever is the first, you have to identify the Preraka Karta and put the Kriya, Rijanta Kriya Padam according to the Karta. What is the Vachana, what is the Purusha accordingly. महोदय अत्र पचति पाचयति इट्स अन्य धातवः मध्ये अस्ति या भक्षयति? This is Pachati is an Anya Dhatava. This is अन्य not धातवः। Atti Khadati अति Nasti. खादति। अस्तु महोदय। It's cooking, not eating. I am just resharing it because someone has marked the notations. I'm just resharing it. So, वयम् एकं पुनः एका उदाहरणं स्वीकुर्मः। पाण्डवाः वनम् अगच्छन्। नॉन-रिजन्त् वाक्य दुर्योधनः। तर्हि अत्र प्रेरककर्ता कः? दुर्योधनः। क्रियापदम् अगमयत्। क्रियापदं कर्तारम् अनुसरति। दुर्योधनः अगमयत्। द्वितीया कर्म एव भवति। कुत्र भवति? दुर्योधनः वनम् अगमयत्। प्रेरितकर्ता द्वितीया विभक्तौ भवति। गत्यर्थक धातु अस्ति चेत् दुर्योधनः पाण्डवान् वनम् अगमयत्। दुर्योधनः पाण्डवान् वनम् अगमयत्. So first Prerakakarta and Putak Kriyapadam. Puta, whatever the Karma Padam,
put as it is. Then you see what is the prerit karta, whether it should be in Dvitiya or Tritiya. First, you see whether this particular dhatu, gam dhatu, falls in any of these categories, special categories like nihi, nayati, vahati, khadati, bhakshayati, and pashyati. Does it fall in this category? No. Then I have to go to the second thing. Gati buddhi pratyavasanartha shabda karma akarma kanam anikarta sanau karma. If it is falling in these 5 categories, then Dvitiya. If it is not falling in the first special dhatus nor in the 5 categories, then the prerit kartu will have a Tritiya vibhakti. Understood? आं महोदय। अस्तु, तर्हि वयं क्रमेण अभ्यासं कुर्मः। सुन्दरेश महोदय, भवान् आदौ आरम्भं करोतु। वयं नाटकं पश्यामः। भवति इति प्रेरितकर्ता, प्रेरककर्ता। वयं नाटकं पश्यामः, भवति इति अणिचन्तकर्ता। सुन्दरेश महोदय। अन्म्यूट् भवतु आदौ। अन्म्यूट् भवतु सुन्दरेश महोदय। वयं नाटकं पश्यामः। भवती नाटकं पश्यति। That is why I told you to go step by step. What is the Nijantakarta here? Bhavati. Bhavati. Pashyati will become Kanya kopi ma vadatu kripya. Pashyati, what will be the Nijanta form? Drishya dhatu. Darshayati. Bhavati darshayati. Darshayati. Idanim. Second step, karma padam. Bhavati put the karma padam as it is. Natakam darshayati. Bhavati natakam darshayati. Darshayati. इदानीं प्रेरितकर्ता अथवा प्रेरितकर्तुः का विभक्ति भवति? वयं. First see what is the step I told you, whether it falls in the special category of dhatu, whether it is gati buddhi pratyavasanartha. If not, then tritiya. So what are the dhatu? Just recollect in your mind. What are the special dhatus? Nayati, bhati, atti, khadati, bhakshati, and does it fall here? Chalti, bhashate, lapati, pashyati. तर्हि का विभक्ति भवति अत्र? द्वितीया विभक्ति। तर्हि द्वितीया विभक्तौ किं भवेत्? भवति So we have come up to this. Bhavati natakam darshayati. Darshayati. Now we have to put vayam, where prerit kartuhu vibhakti. अस्मत् शब्द अस्ति। अस्माभिः नाटकं दर्शयति। स्पेशल धातु अस्ति महोदय। पश्यति। द्वितीया। अत्र दर्शयते अस्ति चेत् अत्र अस्माभिः इति भवितुम् अर्हति महोदय। दर्शयते न दर्शयते। Darshayati is a different thing. Let us focus on darshayati at the time because he has used darshayati. Okay.
सुन्दरेश महोदय दर्शयति अस्ति, सो सर्वदा द्वितीया. What will be the द्वितीया बहुवचन of अस्मद शब्द? अस्मत् अहं वयं माम् आवाम् अस्मान्. अस्मान् तर्हि वदतु इदानीं. भवती भवती अस्मान् नाटकं दर्शयति. यदा यदा सत्या भगिनी यदा उक्तवती यदा दर्शयते यदि भवति चेत् अस्माभिः अपि भवितुं शक्नोति, अथवा यदि दर्शयते यदि अस्ति चेत्. परन्तु दर्शयति यदा प्रयोगं कुर्मः चेत् सर्वदा द्वितीया विभक्तौ भवति. You understood, Sudaresh महोदय? Yes, sir. सोमशेखर महोदय. महोदय, महोदय अहं एकं सन्देहः अस्ति. वदतु. अत्र वयं नाटकं पश्यामः, वयं भवतीं नाटकं दर्शयामः अपि भवति वा? That depends who is showing whom. आम्. So here the preraka karta has been given as bhavati. So in that case bhavati natakam pashyati. If you are changing it, though the vakyam will be bhavati natakam pashyati. And then here will be vayam in the case. So bhavati will be in the darshayati preraka karta. Vayam will be in the tritiya. So if in the case of if the karta changes to vayam, so now the bhavati natakam vayam darshayamaha, vayam darshayamaha, vayam natakam darshayamaha, vayam bhavatim natakam darshayamaha. आम् महोदय. अस्तु महोदय, धन्यवादः. बालाः फलानि आनीतवन्तः. सोमशेखर महोदय. पितामहः प्रेरककर्ता. पितामहः आनाययति. First you say whether this dhatu falls in which category. नयति गत्यर्थकः भवति महोदय. परन्तु स्पेशल धातु अस्ति वा? आं महोदय. तर्हि इदानीं मनसि इदानीं वाक्यस्य आरम्भं करोतु. अस्तु किं महोदय. भवेत् क्रमेण गच्छतु. आम्. पितामहः आनाययति. इति तव तु प्रत्ययान्तरूपं खलु. आनीतवन्तः तव तु प्रत्ययः अस्ति. तर्हि वयमपि तव तु प्रत्ययस्य प्रयोगं कुर्मः. पितामहः तव तु of आनीतवान्. Anitavan is a standard, non-nijanta, but what is the nijanta padam? तव प्रत्ययेन कथं भवति महोदय? आनीतवान्. नाययति. Anayayati. आनाययति. This is a lati. Now try and guess the tavatu. Anayayati. आनायवान् वा महोदय? Anaitavan. आनायितवान्. पितामहः Anaitavan. आनायितवान्. पितामहः किम् आनायितवान्? फलानि आनायितवान्. आनायितवान्. पितामहः बालाः. स्पेशल धातु अस्ति. पितामहः बालाभिः फलानि आनायितवान्. अत्र बालाभिः अपि भवति, बालैः अपि भवति. बालाभिः. आम्.
सर्वे अवगच्छन्ति वा? आं महोदय। अतिथयः सभामञ्चे उपविशन्ति। सत्यादेवी। आं महोदय। अतिथयः सभामञ्चे उपविशन्ति। अत्र अतिथयः आयोजकः प्रेरककर्ता। आयोजकः प्रेरककर्ता, अतः आयोजकः उपवेशयति। आयोजकः उपवेशयति। इदानीम् अग्रे। उपवेशयति। And then आयोजकः सभामञ्चे उपवेशयति। नेक्स्ट आयोजकः इदानीं अति मनसि now explain whether they उपविशन्ति or the कर्म धातु falls in any of these categories. स्पेशल उपविशति धातु अस्ति वा? न महोदय। प्रतिबुद्धि मध्ये अस्ति वा? उपविशति अकर्मकधातु हाँ, अत्र। तर्हि अकर्मकाणां युगे अतः द्वितीया विभक्ति मध्ये अस्ति। तो आयोजकः अतिथिं सभामञ्चे उपवेशयति। अतिथि सभामञ्चे उपवेशयति। आयोजकः अतिथीन् सभामञ्चे उपवेशयति। Next one also. No. I want to give you some examples who have kept the videos off. I'm trying to find who can come. And Usha Devi Mahoday. CV Usha Devi जी। शिल्पी विग्रहं निर्माति। राजा। शिल्पी विग्रहं निर्माति। राजा निर्मातयति। राजा पुनः राजा शिल्पेन विग्रहं। Let us go step by step. क्रमेण गच्छामः खलु। फर्स्ट प्रेरककर्ता अनन्तरं णिजन्तक्रियापदं। किं भवति? राजा निर्मातयति। निर्मापयति। इदानीं कर्मपदं। राजा What is the कर्मपदं here? कर्मपदं किमस्ति अत्र? Vigraham is a statue, right? Vigraham. So what the king makes the Shilpi, the Shilpakar do? Shilpaya. No. First you go, let us complete second step. Raja nirmapayati. Raja kim nirmapayati? Raja vigraham nirmapayati. Now the last stage. First we have to see the special dhatus, then gati buddhi, and then the other dhatus. Does it fall in any of them? Raja Shilpaya Vigraham Nirmatayati. Kenakarena Shilpaya. Pullinga Shabda. Pullinga. Nakaranta Shabda. Shilpin. Shilpena. हम ना जाना। Difficult नास्ति। शिल्पिना। इदानीं वदतु। राजा शिल्पिना विग्रहं निर्मापयति। आकारान्त धातुः मध्ये पकारस्य आगमः भवति। द्वितीया वर्गे मया उक्तं खलु। पुगागमः भवति।
धातुः आकारान्त अस्ति। मा इति धातुः अस्ति, नि इति उपसर्गः, निर् इति उपसर्गः, मा धातोः उगागम आदेशः। मापयति, निर्मापयति। You understood? महोदय। Because nirmapayati doesn't fall in any of the special dhatus like nayati, vahati, anayati, bhakshati, atti, khadati, pashyati. Nasti. Then gati, buddhi, pratyavasanatha, shabda karma, akarma kanam. Eteshu api nasti. So the remaining dhatus will have the anikarta as tritiya. Okay? Okay. Now, this is the Vakya Rachna asti, kevalam Rijanta Rupam eva Vaktavyam. So, start. Lakshmi ji, Lakshmi Ramachandran Mahoday. Balaha Patanti, Guruhu. बालाः पठन्ति गुरुः पाठयति Uttama. Guruhu Pathayati. Maithili Bhagini, Aham Pashyami. नमस्कारः महोदय। Namaste. अहं पश्यामि, त्वं दर्शयति, Tvam. त्वं दर्शयसि, Darshayasi. Uttama. Satya Bhagini, Te Yachanti, Vayam. वयं दापयन्ति Vayam. वयं दापयामः Vayam Dapayamaha. Uttamam. Somashekar Mahoday. Balikaha Gitavatyah. Eshaha. बालिका गीतवत्यः एषः गापयति गापितवती एषः गापितवान् Gapitavan. Uttama. Uma Manjunath Mahoday. Te Hasishyanti. Mitram. मित्रं हासयन्ति Kasmin Lakare asti. Hasishyanti. हसिष्यन्ति हासयिष्यन्ति Hasayishyati. Mitram Hasayishyati. Hasayishyati. हासयिष्यति Uttamam. Kanchi Kolapal Mahoday. Mrugaha Dhavitavantah. Vyadaha. व्याधः मृगाः धावितवन्तः व्याधः मृगाः धावितवन्तः व्याधः धावित व्याधः दापयाति व्याधः कृपया पश्यतु पुनः एकवारं व्याधः दापयाति धावितवन्तः इति कृदन्तपदं खलु तवतु प्रत्ययान्तरूपं so accordingly we have to use a tavatu pratyantarupam here तवतु प्रत्यय व्याधः धावित व्याधः धावितवान् व्याधः धावितवान् मृगः धावितवन्तः व्याधः धावितवान् धावितवान् उत्तमम् व्याधः धावितवान्
साउंड बंद कर बैकग्राउंड। धायति व्याधः धायति धायय धाययितवान् क्यों धावितवान? निजन्तरूपं कृतवतु प्रत्यये यकार नास्ति खलु, अनियर तथा कृतवतु प्रत्यय यकार न श्रूयते। धायतवान् इट इज धाययति नो, सो धाय नहीं, सब में वैसा नहीं है। कृतवतु प्रत्यय, कृत प्रत्यय और अनियर प्रत्यय में आपको यह नहीं सुनाई देगा आपको। but it is what we say dhavati, it will be But here it is not changing. Dhavitavan, it's the same. Dhavitavantah. Saman. The table you can see there, it is there. Dhavitvan, okay. So maya gantavyam. Tvaya. You have left out the seventh one, Mahodaya. Okay. Shrutitaha bhuktavantaha. धनिकः। पद्मावती भगिनी। क्षुदिताः what is written, sir? Bhuktavantah. Bhuktavantah. Okay, sir. Dhanikah is the preraka karta. So the Bhuktavantah, Dhanikah, Bhojanam, Bhojayati is correct, sir. Dhanikah. Dhanikah bhojayati. Uttam. Bhojayati. Kim bhojayati? Bhaktam. वो न अस्मिन् केवलं रूपमेव वक्तव्यम्। मया गन्तव्यम्। भोजयति। भोजनं भोजितवान्। भुक्तवन्तः। भुक्तवन्तः is a ktavatu pratyanta rupa. So here also we have to use a ktavatu pratyanta rupa. धनिकः भोजितवान्। भोजितवान्। भोजी स्वरूपं भोजितवान्। सुदिताः भोजनं द्वितीयावृत्ति। Suditan, I can use that. No, we don't have to use it. Just what is connected with a dhanikaha. We will not write the full sentence here. What should come after dhanikaha? Rijanta rupam of this thing. Yeah. Rijanta rupam. Only Rijanta rupam. What should we go to that after dhanika? Preraka karta is dhanika. Then the corresponding Rijanta Rupam. Yeah. Bhojitavan. Ashtamam. Mr. Mrs. Miss Pu. Masti. Shuyate va? Pu Mahodaya Mahodaya va? Vinita Kshirsagar Mahodaya. आम महोदय। हाँ, कृपया प्रयासं करोतु। मया गन्तव्यं त्वया निजन्तरूपं अस्मत् शब्दः अस्ति त्वया। So we see it's already given tvaya. You have to just put the corresponding Rijanta Kriyapadam. That's all. Or Rijanta Krudanta form. Here it is Gantavyam. Which form it is? Which Krudanta is this? Gantavyam. It is Kartari? नहीं, मतलब कौन सा कृदंत है? तवतु है, तव प्रत्यय है, अनियर है, कौन सा प्रत्यय है? It is अनियर। तव्यत प्रत्यय। चलिए,
तव्यत तव्यत। प्रत्यय है तो इसमें तव्यत प्रत्यय रूप क्या होगा गंतव्यम का? तव्यत। आप पहली बार आई हैं क्या कक्षा में? यस सर। तो क्लास प्लीज पूरा आगे वाले वीडियोस देखिएगा, हम लोग ने वहां पर बहुत प्रैक्टिस किया था। ठीक है, और कोई? सविता जी? गच्छेत हाँ, जयंती श्रीकृष्ण भगिनी बदल। गच्छेत गच्छेत नहीं, नहीं गच्छेत तो विधिलिंग लकार कर्तरी में आएगा। न गंतव्य न तव्यत प्रत्यय तव्यत प्रत्यय है। गम्यते इति भवति वा महोदय? नहीं, गमयसि गमितव्यं माता गमयितव्यम गमयितव्यम गमयितव्यम् गमयितव्यम त्वया गमितव्यम् त्वया गमयितव्यम। Now who will participate? Yes, sir. वर्षा जी, महोदय वर्षा भगिनी। महोदय एकनिमिषं हाँ, वदतु। तव्यत् अन्य they all fall under the अव्यय is it? No, why Anya? No. Oh, अस्तु. Suddenly I'm getting confused. It will be krudanta forms. It will have all 7 vibhaktis, 7 into 3 forms. अस्तु. Mahoday, Twa pratyaya Mahodaya. and lyap pratyaya and tumun pratyaya will be avyaya. अत्र पुरुषभेदं नास्ति महोदय तव्यतनीयर् मध्ये। So here we are not, there is a purutapit tvaya eva gamaniyam gamaitavyam. So if you are putting any, say for example, mam gamaitavyam or anything something, then we can have result in corresponding change in the linga. But here it is just the act. Maya gantavyam tvaya gamaitavyam. Mahodaya, Kshamyatam, Maya Gantavyam, which form sentence, Mahodaya? Vidiling lakara, which form? Tavyat pratyantarupam. Tavyat pratyantarupam. कर्मणि प्रयोगे. कर्मणि प्रयोग we can say. So in the when we are using a tavyat or aniyar pratyaya, it will always be in a karmani prayoga. All, yeah. Oh, धन्यवाद. Sarvaihi smaraniyam. Here it is an aniyar pratyaya prayoga. महोदय अहं वदामि वा? हाँ, वदतु। नायकेन नायकेन स्मारयति। अनियर प्रत्यय है, देखिए कैसा रूप है, लास्ट में कैसा आया देखिए। स्मारणीयम् ममता जी, नायकेन अन्य कोपी मा वदतु कृपया। यहाँ पर देखिए स्मरणीयम आया है, तो इसमें समझो पहले हम लोग क्या देखा था कि मेजॉरिटी ऑफ द केस में आगे का जो स्वर होता है उसमें वृद्धि आदेश होता है, तो अकार का आकार होता है, तो इसमें क्या होगा? नायकेन स्मारयति। स्वारयति क्यों होगा? लट लकार नहीं है, ये अनियर प्रत्यय है। स्मारणीयम स्मारणीयम स्मारणीयम। नायकेन स्मारणीयम। सर्वैः स्मरणीयम नायकेन स्मारणीयम। अस्तु महोदय। पिता कृतवान माता मैथिली भगिनी। पिता कृतवान माता कृतवती। It is not that easy. Mata makes the father karitavati. Mata karitavati. So Mata is not that easy. She will always make the Pita do things. She will not do. Okay. Avagamatabhyam sarve. Avagamaniyam. सर्वैः। आम् महोदय। आम् महोदय। आम् महोदय। आम् महोदय।
इदानीं वाक्यं परिवर्तनं करणीयं खलु। यथा अहं शालां गच्छामि, पिता अस्ति क्रिया ऋणजन्तकर्ता, पिता मां शालां गमयति। गच्छामि, पिता मां शालां गमयति। Okay, this is the example. Now let us take the first sentence. Lakshmi Ramachandran Mohoday, Vanaraha kadalifalani khadanti. Balaha. वानराः कदलीफलानि खादन्ति। बालः Step by step, क्रमेण हाँ। गच्छतु। बालः खादयति। बालः, here it is kadalifalani. खादति is वानरान्। Let us put the stage step by step. Yeah. What is the karma padam? बालः कदलीफलानि खादयति। बालः वानरान् कदलीफलानि। नहीं, स्पेशल धातु। स्पेशल धातु। नयति, वहति, अति, खादयति, भक्षयति। खादति comes under. But first we have to see the first exceptional dhatus, right? 6-7 dhatus which are exceptional. Nayati, anayati, vahati, atti, khadati. Khadati comes under that. So this will be dvitiya vibhakti, no? No. Gati buddhi pratyavasanaartha dvitiya. Parantu special dhatus will have tritiya. Tritiya vibhakti. Okay. Then okay, then बालः वानरैः कदलीफलानि खादयति। उत्तमम्। वानरैः कदलीफलानि खादयति। सब समझ में सबको समझ में आ रहा है? सर्वे अवगन्तुं शक्नुवन्ति खलु? आं महोदय। आं महोदय, किन्तु सूत्रं किञ्चित् शनैः क्रमशः आगमिष्यन्ति, चिन्ता मास्तु। शनैः शनैः मनसि आगच्छति। नार्यः शाटिकां दृष्टवत्यः आपणिकः। सुषमा भगिनी प्रयत्नं करोति वा? नार्यः शाटिकां दृष्टवत्यः। आपणिकः प्रेरककर्ता। नहीं, आप प्रयत्न करिए। नहीं क्यों? आपने पूरा सभी क्लास अटेंड किए हैं, आपको आना चाहिए। प्रयत्न करिए। दृष्टवत्यः नहीं, सबसे पहले हम लोग क्या देखे? दृष्टवत्यः आपने देखा है, कौन सा प्रत्यय है बताइए? कौन सा प्रत्यय हुआ? हाँ, तवतु प्रत्यय। अब तवतु प्रत्यांत रूप आपको निजंत में बैठाना है। तो बालः यहाँ पर है, सॉरी आपणिक है। आपणिक प्रथमा विभक्ति में एक वचन है। तो दृश्य धातु का क्या होगा? जिसमें यकार नहीं लगता है, दर्शयति लटी में है। तो क्या होगा? आपणिकः, जिसे मैंने दर्शितवती पहले यूज किया था, इसमें क्या होना चाहिए? आपणिकः पुल्लिंग शब्द। दर्शितवान। दर्शितवान। आपणिकः दर्शितवान। सबसे पहला स्टेप कंप्लीट हुआ। अब क्या दिखाया उसने? आपणिकः शाटिकां दर्शितवान। शाटिकां दर्शितवान। नाउ अब तृतीया। So you have said पश्यति। हाँ, पश्यति द्वितीया। द्वितीया। तो नार्यः का द्वितीया बताइए। नारी, नार्यौ, नार्यः। That will be नारी, नदी शब्दवत्। या नदी, नद्यौ, नद्यः। नदीं, नदीः। नदीः। नारीः। Yes sir. हाँ, तो आपणिकः
आपनिकः नारीः शाटिकां दृष्टवान् दर्शितवान् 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 आपणिकः नारीः नारीः शाटिकां दर्शितवान्। यस थैंक समझ में आया? यू नहीं क्यों होगा आपसे? हमारे क्लास में सबसे होगा। थैंक वयं काशीं यामः। पुत्रः सत्या देवी। आं महोदय। वयं पुत्रः काशीं यामः। पुत्रः वयं काशीं यामः। पुत्रः यापयति। हम्म, पुत्रः काशीं यापयति। पुत्रः वयं तृतीय इति अन्यदातवः मध्ये अस्ति, अतः अस्माभिः काशीं यापयति। कुत्र अन्य स्पेशल धातुः मध्ये अस्ति? याप धातु। याप धातु, या धातु, इट्स नॉट याप। या या धातु, धातु। ओके, या धातु तृतीय विभक्ति। पेंट। गति बुद्धि, गति बुद्धि। ओ ओके, देन वयम् अस्मान् काशीं यापयति। पुत्रः अस्मान् काशीं यापयति। So what I have tried and tell you again and again, remember the first 6 to 7 special dhatus. Nayati, anayati, vahati, khadati, atti, pakshayati, and darshayati. How All spent this. comes under gadyarthaka dhatu, Mahodaya? I can't understand. So this is Yapayati. yati. Yati is kamayati. I mean the same thing. Kamayati. Okay. Yati gacchati. इदानीं मैथिली भगिनी चतुर्थवाक्यम्। I am getting the difficult one. Wow. I am giving you difficult one. Sarve karmashah upavisheyuh. This is in Vidiling Bahuvachanam. Bhavan upavishatu upaveshay. विश धातु उपविशतु। विश को क्या आदेश? इकार रघु ईक को क्या आदेश होता है? गुण आदेश होता है। ई को क्या आदेश होगा? ये ए। क्या होना चाहिए विश को? वेशयित। उपवेशयेत्। उपवेशयितु। भवा तू क्यों आएगा? तू होने से लोट लकार हो गया। ये विधिलिंग लकार है, आप ही ने बताया विधिलिंग लकार है। तो उपवेशयेत्। उपवेशयेत्। भवान् उपवेशयेत्। भवान् क्रमशः उपवेशयेत्। भवान् उपवेशयेत् कीदृशः धातु अस्ति? उपवेशयेत्, because I'm still not गति बुद्धि प्रत्यवसानात् शब्द कर्म अकर्मकाणाम्। अकर्मक धातु अस्ति। So it should be in the भवान् सर्वान् क्रमशः सर्वान्। सर्वान् गति बुद्धि प्रत्यवसानात् शब्द कर्म अकर्मकाणाम् अनिकर्ता सणौ कर्म। कर्म संज्ञा भवति। सो सर्वे अस्ति तर्हि सर्वान्। भवान् सर्वान् क्रमशः उपवेशयेत्। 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 It will come gradually. So it will not come in couple of classes. You study over and over again, see the videos, and then gradually. अब अभी आपको बुरा लग रहा होगा तो ऐसा मत करिएगा कि इमीडिएटली आपको सब समझ में आ रहा है। धीरे धीरे हम समझाने की कोशिश करते हैं। आप एक दो बार वीडियो देखेंगे तो आपको ठीक समझ में आ जाएगा। अस्तु महोदय। बट अभ्यास तो करना पड़ेगा, वो तो आपको ही करना पड़ेगा, मैं नहीं कर सकता आपके लिए। सिर्फ संडे आपको किताब खोलनी होती है तो संडे होने से नहीं होगा, आपको बाकी 2-3 दिन भी किताब खोलनी पड़ेगी। चलिए सुंदरेश महोदय, पंचमं वाक्यम्। अनुचरः अनुचराः आभरणानि चोरयन्ति। नायकः
सर चोरयति चुरे आपको मैंने सबसे पहले क्वेश्चन था वो किसमें लगता है, केभ्य धातुभ्य विधीयते, चुरादिगणस्य धातुभ्य स्वार्थे चुर विधीयते एंड चुरादिगणस्य धातु प्रेरणार्थके अपि विधीयते। रूपे भेदः न भवति, शब्द अर्थे भेदः भवति। रूपं समानमेव भवति। नायकः अनुचरे अनुचरैः स्टेप वाइज ओके नायकः निजन्त क्रियापदम् चोरयति नायकः चोरयति। चोरयति इदानीं किं चोरयति? नायकः आभरणानि चोरयति। इदानीं नायकः अनुचरैः आभरणानि चोरयति। नायकः अनुचरैः आभरणानि चोरयति। देवाः अमृतं पिबन्ति। सत्यादेवी महोदय। श्रीहरिः पिबन्ति पादातु पाययति। श्रीहरिः अमृतं पाययति। श्रीहरिः भक्षयति। सो तृतीया देवैः अमृतं पाययति। So it is not Correct. in the special dhatus, right? It's not in the special Kad bhakshayati kadati. Atti. So pa dhatu is the gati buddhi. In the case, it will be dvitiya. Dvitiya. So devan amritam payayati. Payayati. Vinita Mohoday, prashna asti va? नेक्स्ट मैं करूं? करो करिया। छात्राः काव्यं पठन्ति। गुरुः पाठयति। गुरुः काव्यं पाठयति। गुरुः छात्रान् काव्यं पाठयति। उत्तम। क्यों छात्रान् आया, छात्रैः क्यों नहीं आया? बहुवचन अस्ति न छात्राः। नहीं, मैंने मेरा क्वेश्चन समझिए आप। छात्रान क्यों आपने बोला, छात्रैः क्यों नहीं बोला, तृतीया क्यों नहीं बोला आपने? अच्छा हाँ, नॉट स्पेशल धातु, स्पेशल धातु नहीं है यहाँ पे। बुद्धि गति बुद्धि मध्य। हाँ आप अच्छा, अब 8वां भी आप ही ट्राई करिए। हाँ अच्छा। गुरुः लिखन्ति। हाँ गुरुः लेखयति। गुरुः काव्यं लेखयति। गुरुः लेखयति बुद्धार्थक लेखयति। बुद्धार्थक है ना ये। आप सोचिए, मैं नहीं बोलूंगा। हाँ गुरुः छात्राभिः काव्यं लेखयति। छात्राभिः अथवा छात्रैः। क्यों आपने ये आपके माइंड में आया, क्या चीज आपके माइंड में आया था इसमें? ये बुद्धात्मक है ना, मतलब ये जो तो बुद्धियात्मक होता तो द्वितीय होना चाहिए। गति बुद्धि में तो द्वितीय लगती है ना। हाँ जैसे आपने पठंती को आपने बोला कि बुद्ध्यर्थक है, बुद्ध्यर्थक नहीं है, शब्द कर्मणा है। पठंती पठ धातु शब्द कर्म है, तो इसीलिए द्वितीय आई। आपका वो सच है, लेकिन मैंने आपको तृतीय इसीलिए करवाया कि लिख धातु है वो और किसी में नहीं आती, वो स्पेशल धातु भी नहीं है और गति शब्द गति बुद्धि में भी नहीं आती, इसीलिए उसमें तृतीया लगती है। आपको मैंने जो मुझे डिफरेंस आपको बताना था, ये डिफरेंस है। लिख धातु स्पेशल धातु भी नहीं है और बुद्ध्यर्थक भी नहीं है, जो छात्र ही बैलेंस धातु में आएगी, वो रेस्ट ऑफ द धातु। बट पठ धातु है वो शब्द कर्मणा है, शब्द कर्मा जिसका है तो उसमें द्वितीय लगनी चाहिए, तो उसमें आपको छात्रान आएगा।
अथवा छात्रा भी न? हाँ देन् पठन्ति। महोदय किमर्थं सिक्स्त् छात्राः वन् अथवा पिबति छात्रान्, क्या चीज? सिक्स्त् सेण्टेन्स् छात्रा सिक्स्त् वन् हरिः पिबति इति किमर्थं द्वितीया अश्नार्थे द्वितीया विभक्ति गति बुद्धि प्रत्यवसानार्थ. What is the standard? It's a pratyavasana to drink, to eat. Standard will have a dvitiya vibhakti unless these are ati and bhakshayati and khadayati. All these dhatu except pa dhatu doesn't fall in a special category. It comes under gati buddhi. So it will be dvitiya. Understood, everyone? महोदय अत्र पठन्ति इति बुद्धि मध्ये अस्ति खलु तत्र न, शब्दकर्म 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 देन् द्वितीया अत्र विभक्ति. द्वितीया विभक्ति लिखन्ति इति छात्रैः तृतीया विभक्ति. It is not falling in the gati buddhi. अस्तु. Now, ninth one. महोदय अहं प्रयत्नं करोमि वा? हाँ करो. वीडियो आप खोलिए पहले, हम भी देख सके आपको, सभी देख सके आपको. छात्राः काव्यार्थम् अवगच्छन्ति. गुरुः अवगम्यति. नहीं, गम्यति होता है क्या? गमयति, अवगमयति. गुरुः अवगमयति. गुरुः काव्यार्थम् अवगमयति. गुरुः छात्रान् काव्यार्थम् अवगमयति. उत्तम. क्यों छात्रान् आया? क्योंकि ये गत्यार्थ धातु है तो द्वितीय लगेगा. गत्यर्थ नहीं है. अवगमयति का मतलब समझना होता है. खाली गम धातु देख करके उसको आपने बोल दिया गत्यर्थक है, नहीं. अव उपसर्ग लगा है तो उसमें पूरा चेंज हो गया. अवगमनम मतलब तो समझना होता है. बुद्ध्यर्थ धातु हो जाती है वो. अस्तु महोदय, बुद्ध्यर्थ धातु. अवगमयति. गम तो गमयति only. हाँ, गम तो गमयति नहीं होता है ये आपका, लेकिन ठीक है, लेकिन क्लासिफिकेशन रॉन्ग है. गमयति परंतु अवगमयति इज डिफरेंट. I will try next. यानम वेगेन चलति. I will Who wants try to next. try? I will try. अहं वदामः. जयंती I will. महोदय. हाँ, जयंती जी वदतु. चलति युवकः. And chalati is it is gamanam. हाँ. Then युवकः. Chalati means chalayati it will be. Then yanam vegena chalayati. So yuvakena युवकः is a karta. karta. So karta will have prathama. Yuvakena. क्यों? Why तृतीया? युवकः is a निजंत कर्ता, always प्रथमा. प्रथमा. Okay. युवकः निजंत क्रियापदम. चालयति. हाँ, युवकः चालयति. इदानीं युवकः चालयति. हाँ. किं चालयति? वेगेन चालयति also. किं चालयति? यानम. हाँ, क्यों? युवकः यानम वेगेन चालयति. आपका सच है. हाँ, इंट्रांसिटिव. इंट्रांसिटिव है, इसलिए द्वितीया. आपको समझना है क्यों. अकर्मक. अकर्मकः. ठीक है. तर्हि वयं कितना है और मैं इसको आपको होमवर्क में दे दूंगा. ठीक है, बाकी आप कोशिश करिए. मैंने आंसर्स भी लिखे हैं. पहले आंसर्स कोई नहीं देखेगा. कोशिश करिएगा कि अपने आप करें. चीटिंग नहीं, एकदम. Okay. I will put this along with the answers in the group Karpatram, and then we all do the practice of all the sentences given. And if you still don't understand, please connect with me. Okay. महोदय, don't send answers महोदय. Answers है. आंसर इसमें मैंने लिखा हुआ है, लेकिन आप लास्ट मत देखिएगा.
आप मत देखिए, तो आपके हाथ में है, देखना नहीं देखना तो। Yes, sir. Sure. अस्तु महोदय। बहु स्थगयामः। सम्यक् वर्गः महोदय।